श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् एकोनपञ्चाशः सर्गः। भिक्षुवेश परित्याग पूर्वं धृतनिजरूपो रावणः सान्त्ववोक्त्या सीतां परिगृह्य रते निवेशयन् लंकां प्रतस्ते। गिरिनगन दीप भृति स्वहरणावृत्तं रामाय निवेदयितुम् आक्रंद्य प्रार्थयन्माना सीता अध्वनि प्राप्त जटायुषम् उच्चैराकृष्य स्ववृत्तं रामाय निवेदयितुम् प्रार्थयते। सीताया वचनं श्रुत्वा दशग्रीवः प्रतापवान् हस्ते हस्तं समाहन्य चकार सुमहत् वपुः। समैथिलीं पुनर्वाक्यं बभाषे वाक्यकोविदः नोन्ममत्तया श्रुतौ मन्ये मम वीर्यपराक्रमौ। उद्वहेयम्बुजाभ्यां तु मेदिनीमम्बरे स्थितः अपिबेयं समुद्रं च मृत्युं तु हन्यां रणे स्थितः। अर्कं तु द्यां शरैस्तीक्ष्णैर् विभिन्द्यां हि महीतलं कामरूपेण उन्मत्ते पश्य मां कामरूपिणम्। एवमुक्तवतस्तस्य रावणस्य शिखिप्रभे क्रुद्धस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः। सद्यः सौम्य परित्यज्य तीक्ष्णरूपं स रावणः स्वं रूपं कालरूपाभं भेजे वैश्रवणानुजः। संरक्तनयन श्रीमान् सप्तकाञ्चनभूषणः क्रोधेन महताविष्टो नीलजीमूतसन्निभः। दशास्यो विंशतिभुजो बभूवक्षणदाचरः सपरिव्राजकच्छद्म महाकायो विहायत। प्रतिपेदे स्वकं रूपं रावणो राक्षसाधिपः संरक्तनयनक्रोधा जीमूतनियनिचयप्रभः। रक्ताम्बरधरस्तस्तौ स्त्रीरत्नं प्रेक्ष्य मैथिलीम् तामसितकेशान्तां भास्करस्य प्रभामिव वसनाभरणोपेतां मैथिलीं रावणो ब्रवीत्। त्रिषु लोकेषु विख्यातं यदि भर्तारमिच्छसि मामाश्रय वरारोहि तवाहं सदृशः पतिः। मां भज स्वचिराय त्वं अहं श्लाघ्यः पतिस्तव नैव चाहं क्वचिद् भद्रे करिष्ये तव विप्रियं। त्यज्यता मानुषो भावो माये भावः प्रणीयतां राज्याच्युत मसिद्धार्थं रामं परिमितायुतं परिमितायुपं कैर्गुणैरनुरक्तासि मूढे पण्डितमानिनि। यस्त्रियो वचनाद् राज्यं विहाय सुहृज्जनम् अस्मिन् व्यालानुचरिते वने वसति दुर्मतिः। इत्युक्त्वा मैथिलीं वाक्यं प्रियार्हां प्रियवादिनीम् अभिगम्य सुदुष्टात्मा राक्षसः काममोहितः जग्राह रावणः सीतां मृदः स्वेरोहिणीमिव। वामेन सीतां पद्माक्षीं मूर्धचेशुकरेण सह पूर्वोस्तु दक्षिणेनैव परिजग्राहपाणिना। तं दृष्ट्वा गिरिशृङ्गाभं तीक्ष्णदंष्ट्रं महाभुजं प्राद्रवन् मृत्युसङ्काशं भयातावन देवताः। मचरा मायामयो दिव्यः खरयुक्तः करस्वनः। प्रत्यदृश्यत मे हे माङ्गो रावणस्य महारथः। ततस्तां परुषैर्वाक्यैरभितर्ज्य महास्वनः अङ्गेनादाय वैदेहीं रथमारोहयत् तदा सा गृहीता गृहीतातिचुक्रोश रावणेन यशस्विनी। रामेति सीता दुःखाता रामं दूरं गतं वने।
ताम कामांस कामार्थः यं पन्नगेन्द्रवधूमिव विचेष्टमानमादाय उत्पपातापरावणः ततः स राक्षसेन्द्रेण अद्रियमाणा विहाय सा वृषं चुक्रोशमत्तेव भ्रान्तचित्ता यथातुरा हा लक्ष्मण महाबाहो गुरुचित्तप्रसादक क्रियमाणां न जानीषे राक्षसा कामरूपिणा जीवितं सुखमर्थं च धर्महेतोः परित्यजन् ध्रियमानामधर्मेण मां राघवन पश्यसि ननु नामा विनीतानां विनेतासि परन्तप कथमेवं विधं पापं न त्वं शाधिः रावणम् ननु सद्यो विनीतस्य दृश्यते कर्मणः फलं कालोऽप्यङ्गी भवत्यत्र सस्यानामिव पक्त्वये त्वं कर्म कृतवानेतत् कालोपहतमे चेतनः जीवितान्तकरं घोरं रामाद्वयसमासनमाप्नुहि हन्तेदानीं स का मातु कैकेयी बान्धवैः सह अह्येयं धर्मकामस्य धर्मपत्नी यशस्विनः आमन्त्रये जनस्थानं कर्णिकारांश पुष्पितां क्षिप्रं रामाय संसब्धं सीतां हरति रावणः माल्यवन्तं शिखरिणं वन्दे प्रस्रवणं गिरिं क्षिप्रं रामाय संसध्वं सीतां हरति रावणः हंससारससन्धृष्टां वन्दे गोदावरीं नदीं क्षिप्रं रामाय शंसध्वं सीतां हरति रावणः दैवतानि च यान्यस्मिन् मन्वने विविधपादपे नमस्करोभ्यहं तेभ्यो भर्तुशंसतमामृतां यानि कानि च तप् यत्र सत्त्वानि विविधानि च सर्वाणि शरणं यामि मृगपक्षिगणानि वै ह्रियमाणं प्रियां भर्तुः प्राणेभ्योऽपि गरीयसीं विवशा ते हृता सीता रावणेनेति शंसत विदित्वा तु महाबाहुरमुत्रापि महाबलः आनेष्यति पराक्रम्य वैवस्वत हृतामपि सा तदा करुणावाचो विलपन्ति सुदुःखिता वनस्पतिगतं गृध्रं ददर्शायतलोचना सा समुद्वीक्ष्य सुश्रोणी रावणस्य वशङ्गता समाक्रन्दद्भयपरा दुःखोपहितया गिरा जटायो पश्यमामाय हियमानामनावनातवत् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा नैष वारयितुं शक्यस्त्वया क्रूरो निशाचरः सत्त्ववाञ्छितकाशी च सायुधैश्चैव दुर्मतिः रामाय तु यथा तत्त्वं जटायो हरणं मम लक्ष्मणाय च तत्सर्वम् आख्यातव्यमशेषतः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे एकोनपञ्चाशः सर्गः।